श्री हरि शरणम। आप सभी को जय श्री राधे, जय श्री कृष्णा। अगर आप कर्मकांड, पूजा मंत्र विधि, स्तोत्र, व्रत कथा व सनातन धर्म से जुड़ी समस्त जानकारी प्राप्त करना चाहते हैं तो इस YouTube चैनल को अभी सब्सक्राइब करें। ओम नमो भगवते वासुदेवाय। श्रीमद्भागवते प्रथम स्कंधे चतुर्थोऽध्यायः। व्यास उवाच इति ब्रुवाणं संस्तूय मुनीनां दीर्घक्षत्रिणां वृद्धः कुलपतिः सूतं बृहवृचः शौनको ब्रवीत्। शौनक उवाच सूत सूत महाभाग वदनो वदताम्बर कथां भागवतीं पुण्यां यदाह भगवाच्छुकः कस्मिन् युगे प्रवृत्तेयं स्थाने वा केन हेतुना कुतः संचोदितः कृष्णः कृतवान् संहितां मुनिः। तस्य पुत्रो महायोगी समदृङ्निर्विकल्पकः एकान्तमतिरुन्निद्रो गूढो मूढ इवेयते। दृष्ट्वा नुयान्तमृषिमात्मजमाप्यनग्नं देव्यो ह्रिया परिदधुर्न सुतस्य चित्रं तद्वीक्ष्य पृच्छति मुनौ जगदोस्तवास्ते स्त्रीपुंभिधानतु सुतस्य विविक्तदृष्टेः कथमालक्षितः पौरैः सम्प्राप्तः कुरुजाङ्गलाम् उन्मत्त मूकजडवद्वेचरन् गजसाहवे। कथं वा पाण्डवेयस्य राजर्षेर्मुनिना सह संवादः समभूतात् यत्रैषा सात्वती श्रुतिः सा गोदोहनमात्रं हि गृहेषु गृहमेधिनाम् अवेक्षते महाभागस्तीर्थे कुर्वंस्तदाश्रमम्। अभिमन्युसुतं सूत प्राहुर्भागवतोत्तमम् तस्य जन्म महाश्चर्यं कर्माणि च गृहीणीनः। सा सम्राट् कस्य वा हेतोः पाण्डूनां मानवर्धनः प्रायोपविष्टो गङ्गाया मनाधृत्याधिराट् श्रियम्। नमन्ति यत्पादनिकेतमात्मनः शिवाय हानीय धनानि शत्रवः कथं सवीरः श्रियमङ्गदुस्त्यजां युवै सतोत्सृष्टुमहों सहासुभिः। शिवाय लोकस्य भवाय भूतये य उत्तमश्लोकपरायणा जनाः जीवन्ति नात्मार्थमसौ पराश्रयं मुमोच निर्विद्य कुतः कलेवरं तत्सर्वं नः समाक्षस्व पृष्टो यदिह किञ्चन मन्ये त्वां विषये वाचांस् स्नातमन्यत्र छान्दसात्। सूत उवाच द्वापरे समनुप्राप्ते तृतीये युगपर्यये जातः पराशराद्योगी वासव्यां कलया हरेः। सा कदाचित् सरस्वत्या उपस्पृश्य जलं शुचे विविक्तदेश आसीन उदिते रविमण्डले परावरज्ञः स ऋषिः काले नाव्यक्तरंहसा युगधर्म व्यतिकरं प्राप्तं भुवि युगे युगे भौतिकानां च भावानां शक्तिह्यासं च तत्कृतम् अश्रद्धानान्निः सत्त्वान् दुर्मेधान् हिरासितायुषः दुर्भगांश्च जनान् वीक्ष्य मुनिर्दिव्येन चक्षुषा सर्ववर्णाश्रमाणानां यद्दधौ हितममोघधृक् चातुर्होत्रं कर्मशुद्धं प्रजानां वीक्ष्य वैदिकं व्यदधाद् यज्ञसन्तत्यै वेदमेकं चतुर्विधं ऋग्यजुः सामाथर्वाख्या वेदाश्चत्वार उदधृताः इतिहासपुराणं च पञ्चमो वेद उच्यते। तत्र
तत्र गर्वेदधरः पैलः सामगो जैमिनिः कविः वैशम्पायन एवैको निष्णातो यजुषामुत अथर्वाङ्गिरसामासीत् सुमन्तुर्दारुणो मुनिः इतिहासपुराणानां पितामेरो महर्षणः ता एतऋषयो वेदं स्वं स्वं व्यसन्ननेकधा शिष्यैः प्रशिष्यैस्तत्शिष्यैर्वेदास्ते साखिनो भवन् ता एव वेदा दुर्मेधैर्धार्यन्ते पुरुषैर्यथा एवं चकार भगवान् व्यासकृपणवत्सलः स्त्रीशूद्रद्विजबन्धूनां त्रयीना श्रुतिगोचरा कर्मश्रेयसि मूढानां श्रेय एवं भवेदिह इति भारतमाख्यानं कृपया मुनिना कृतम् एवं प्रवृत्तस्य सदा भूतानां श्रेयसि द्विजाः सर्वात्मकेनापि यदा नातुष्यद्धृदयं ततः नाति प्रसीदधृदयः सरस्वत्यास्तटे शुचौ वितर्कयन् विविक्तस्थ इदं प्रोवाच धर्मवित् धृतवृतेन किं धृतवृतेन हि मया छन्दांसि गुरवोऽग्नयः मानिता निर्व्यलीकेन गृहीतं चानुशासनं भारतव्यापदेशेन ह्याम्नायार्थश्च दर्शितः दृश्यते यत्र धर्मादि स्त्रीशूद्रादिभिरप्युता तथापि बत मे दैहो यात्मा चैवात्मना विभुः असम्पन्न इवा भाति ब्रह्मवर्चस्य सत्तमः किं वा भागवता धर्मा न प्रायेण निरूपिताः प्रियाः परमहंसानां ता एव ह्यच्युतप्रियाः तस्यैवं खिलमात्मानं मन्यमानस्य खिद्यत कृष्णस्य नारदोऽभ्यागाद् आश्रमं प्रागुदाहृतं तमभिज्ञाय सहसा प्रत्युत्थायागतं मुनिः पूजयामास विधिवन् नारदं सुरपूजितम्। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषीयोपाख्याने चतुर्थोत्सवः। श्रीकृष्णाचरण कमलार्पणमस्तु। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः।